अथ चतुर्विंशतितमम् दशकम् हिरण्याक्षे पौत्रि प्रवरवपुषा देव भवता हते शोकक्रोधग्लपितधृतिरेतस्य सहजः हिरण्यप्रारम्भः कशिपुरमराराति सदसि तव किलवधार्तम् मधुरिपो विधातारम् घोरम् स खलु तपसि त्वा न चिरतः पुरः सुरनरमृगाद्यैरनिधनम् वरम् लब्ध्वा जगदिह भवन्नायकमिदम् निहन्तुम् त्वाम् भूयस्तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्दधित हृदये सूक्ष्मवपुष नदन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् भियायातं मत्वा स खलु ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणेरधिगत भवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्य त्वै रतिम् गतस्त्वद्भक्ताना वरद परमोदाहरणता सुरारीणाम् हास्यम् तव दुष्टात्मा गुरुभिरशिशिक्षिरममुम् गुरुप्रोक्तम् चासाविदमिदमभद्राय दृढमित्यपाकुर्वन् सर्वम् तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठम् किमित परिपृष्टेथ तनये भवद्भक्तिम् वर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत् पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर पैरदृष्टोप्यन सनागरा हरविधुतः गिरिंद्रावक्षिप्तोप्यहा परमात्मन नैविभो त्वयि न्यस्तात्मत्वाद् किमपि ननिपीड़ा मभजतः ततः शंका विष्टः सपुनरति दुष्टों स्याजनकः गुरुक्त्यातद्गेहे कीलवरुणापाशेस्तमरुणः गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वम् परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलम् त्वत्स्तुतिपरम् रुषान्धः प्राहीनम् कुलः बलमिति ैकुण्ठस्तव च जगतां चापि स बलम् स एव त्रैलोक्यम् सकलमिति धीरोऽयमगधीत् अरे क्वासौ क्वासौ सकलजगदात्मा हरिति प्रभिन्ते स्म स्तम्भम् चरितकरवालोदिति सुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन्मृडय श्री हरये नमः